देवो शान्तिरन्तरिक्षगो शान्ति पृथिवी शान्तिरापः शान्ति रोगदया शान्ति वासपतया शान्ति विषेदेवा शान्ति ब्रह्म शान्ति सर्वगो शान्ति सर्वांगे हरितम मुक्तावली शोभितम गोपाय प्रविष्टयम गोपालचूडामणि स्नानासन प्रालयतुकालभवानि च इमानि पुष्पाणि मनोहराणि पुष्पाञ्जलि समर्पयामि श्रीगणेशदेवताभ्यो नमः। ॐ सर्वमङ्गलमङ्गलं शिवसराधसाधिके शरणे त्र्यम्बके गौरे नारायणी नमस्तुते। लाभचेष्टा पुरचेष्टा कुमात्मना अनिष्टं बलप्रभुकानां गोष्ठितैव प्रबोधयेत्। ॐ भूरसे भमिरसे दिदिरसे विशसदाय भुवनधान्यमसे धिनुहि देवा प्रणाय त्वा व्यानाय त्वा दानाय त्वा त्रिगदावरोषितिमायुके दानुदेवो। ॐ हरि ओं तस् तस् तसः विष्णु विष्णु अति इत्यादि पूर्वसङ्कल्पः शीघ्रवस्तु अति अमुक नाम गोत्रस्य प्राय दिव्ये नमः। ॐ श्री गङ्गादि श्रीगणेश देवताभ्यो नमः। ॐ महागणानन्त गणपति गोभावे प्रियनान्त देवति गोभावे नीनान्त निपति गोभावे वसुभवाहमजानि गर्भतं तमजासि गर्भतं महादि। अच्छा तल पिलाना ॐ आग्नेन रजसः व्रतमानो निवेशन्नमृतञ्जरतना भुवयानि प्रसन्न पाहि। ॐ श्रीगणेशदेवताभ्यो नमः। हरि ओम आइघे त्वाइघे तोर्धे त्वा। ॐ महाबन्धराद्रादिष्टं करिष्यतो मिशरी सर्वभूतानां तानि उपयोष्यम अक्षिण्णामेव दन्ताय प्रिय अस्तुगत अस्तुगत स्वभावनता जीवजा भिन्नते हरिहर। ॐ श्रीगणेशदेवताभ्यो नमः। ॐ श्रीगणेशदेवताभ्यो नमः। नमस्कार। हरि ओम षष्ठी नायन।